अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे पञ्चत्रिंशः सर्गः। तां तु रामकथां श्रुत्वा वैदेही वानरर्षभात् उवाच वचनं सान्त्वम् इदं मधुरया गिरा। क्व ते रामेण संसर्गः कथं जानासि लक्ष्मणम्। वानराणां नराणां च कथमासीत् समागमः। यानि रामस्य लिङ्गानि लक्ष्मणस्य च वानरा तानि भूयः समाचक्ष्वा न मां शोकः समाविशेत्। कीदृशं तस्य संस्थानं रूपं रामस्य कीदृशम्। कदमूरु कदं बाहु लक्ष्मणस्य च संसमे। एवमुक्तस्तु वैदेह्या हनुमान् मारुतात्मजः। ततो रामं यथा तत्त्वम् आख्यातुमुपचक्रमे। जानन्ती पत दृष्ट्या मां वैदेही परिपृच्छसि। भक्तुः कमलपत्राक्षी संस्थानं लक्ष्मणस्य च। यानि रामस्य चिह्नानि लक्ष्मणस्य च यानि वै लक्षितानि विशालाक्षी वदतः शृणुतानि मे। रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्न प्रसूतो जनकात्मजे। तेजसादित्य सङ्काशः क्षमया पृथ्वी समः। बृहस्पति समो बुद्ध्या यशसा वासवोपमः। रक्षिता जीवलोकस्य स्वजनस्याभिरक्षिता। रक्षिता स्वस्य वृत्तस्य धर्मस्य च परन्तपः। रामो भामिनि लोकस्य चतुर्वर्णस्य रक्षिता। मर्यादां च लोकस्य कर्ता कारयिता च सः। अर्चिष्मानर्चितोत्यर्थं ब्रह्मचर्यव्रते स्थितः। साधूनामुपकाराज्ञ प्रचाराज्ञश्च कर्मणाम्। राजविद्या विनीतश्च ब्रह्मणानामुपासिता। श्रुतवान् शीलसम्पन्नर्विनीतश्च परन्तपः। यजुर्वेद विनीतश्च वेदविद्भिः सुपूजितः। धनुर्वेदे च वेदेषु वेदाङ्गेषु च निष्ठितः। विपुलांसो महाबाहुर्कम्बुग्रीवः सुभाननः। गूढजत्रुः सुताम्राक्षो रामो देवी जनैः श्रुतः। दुन्दुभिस्वन निर्घोषस्तिघ्नवर्ण प्रतापवान्। समः समविभक्ताङ्गो वर्णं श्यामं समाश्रितः। त्रिस्तरस्त्रिप्रलम्भश्च त्रिसमस्त्रिषु चोन्नतः। त्रित्रामस्त्रिषु च स्निग्धो गम्भीरस्त्रिषु नित्यसः। त्रिवळीवांस्त्रव्यनक्तश्चतुर्व्यङ्गस्त्रिशीर्षवान्। चतुष्कलश्चतुर्लेखश्चतुष्पुष्टिश्चतुस्समः। चतुर्दश समद्वन्द्वश्चतुर्दंष्ट्रश्च चतुर्गतिः। महोस्तहनुनासश्च पञ्चस्निग्धोऽष्टवंशवान्। दश पद्मो दश बृहत् त्रिभार्वा व्याप्तो द्विशुक्लवान्। षडन्नतो नवतन त्रिभार्व्याप्नोति राघवः। सत्यधर्मपरः श्रीमान् सङ्ग्रहानुग्रहे रतः। देशकालविभग्ना सर्वलोकप्रियं वदः। भ्राता च तस्य द्वैमात्रः सौमित्रपराजितः। अनुरागेण रूपेण गुणश्चैव तथा विदः। आबुभौ नरशार्दूलौ त्वद्दर्शनसमुत्सकौ। विचिन्त्वन्तौ महिं कृत्स्नाम् अस्माभिरभिसङ्गतौ। त्वामेव मार्गमाणौ तौ विचरन्तौ वसुन्धराम्। ददर्शतुर्मृगपतिं पूर्वाजेनावरोपितम्। ऋष्यमूकस्य पृष्ठे तु
बहुपादपसङ्कुले भ्रातुर्भयात्तमासीनं सुग्रीवं प्रियदर्शनम् वयं तु हरिराजन्तं सुग्रीवं सत्यसङ्गरम् परिचर्यास्महे राज्यात् पूर्वजेनावरोपितम् ततस्तौ चीरवसनौ धनुप्रवरपाणिनौ ऋष्यमूकस्य शैलस्य रम्यं देशमुपागतौ सतौ दृष्ट्वा नरव्याघ्रौ धन्विनौ वानरर्षभः अवप्लुतो गिरेस्तस्य शिखरं भयमोहितः ततः स शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः तयो समीपं मामेव प्रेषयामास सत्वरम् तावहं पुरुषव्याघ्रो सुग्रीववचनात् प्रभु रूपलक्षणसम्पन्नौ कृताञ्जलिरुपस्थितः तौ परिज्ञाततत्त्वादौ मया प्रीतिसमन्वितौ पृष्ठमारोप्य तं देशं प्रापितौ पुरुषर्षभौ निवेदितौ च तत्त्वेन सुग्रीवाय महात्मने तयोरन्योन्यसल्लपात् भृंशं प्रीतिरजायत ततस्तौ प्रीतिसम्पन्नौ हरीश्वरनरेश्वरौ परस्परकृताश्वासौ कथया पूर्ववृत्तया ततः स सान्त्वयामास सुग्रीवं लक्ष्मणाग्रजः स्त्रीहेतोर्वालिना भ्रात्रा निरस्तमुरतेजसा ततस्त्वन्नासजं शोकं रामस्य क्लिष्टकर्मणः लक्ष्मणो वानरेन्द्राय सुग्रीवाय न्यवेदयत् स श्रुत्वा वानरेन्द्रस्तु लक्ष्मणेनेरितं वचः तदासीन्निष्प्रबोध्यर्थं ग्रहग्रस्त इवांशुमान् ततस्तद्गात्रशोभिनी रक्षसा ह्रियमाणया यान्याभरणजालानि पातितानि महीतले तानि सर्वाणि रामाय आनीय हरियूथपाः संहृष्टा दर्शयामास गतिं तु न विदुस्तव तानि रामाय दत्तानि मयैवोपहृतानि च स्वनव्यन्तव्लकीर्णानि तस्मिन् विगतचेतसि तान्यङ्के दर्शनीयानि कृत्वा बहुविधं तव तेन देव प्रकाशेन देवेन परिदेवितं पश्यतस्तानि रुदतस्ताम्यतश्च पुनः पुनः प्रादीपयद्भासरदेस्तानि शोकहुतासनं सहितं च चिरन्तेन दुःखात्तेन महात्मना मायापि विविधैर्वाक्यैर्कृच्छ्रादुत्थापितः पुनः तानि दृष्ट्वा महाबाहुर्दर्शयित्वा महार्महुः राघवः सह सौमित्रः सुग्रीवे सन्न्यवेदयत् स तावादर्शनाधार्ये राघव परितप्यते महता ज्वलत् नित्यम् अग्निनेवाग्निपर्वतः त्वत्कृते तमनिद्रा च शोकश्चिन्ता च राघवम् तापयन्ति महात्मनम् अग्न्यगारामिवाग्नयः तवादर्शन शोकेन राघव प्रपिचाल्यते महता भूमिकम्पेन महानिवसिलोच्चयः काननानि सुरम्याणि नदीप्रस्रवाणि च चरन्नरतिमाप्नोति त्वामुपश्यन् नृपात्मजे सत्वां मनुजशार्दूलः क्षिप्रं प्राप्स्यति राघवः समित्रबान्धवं हत्वा रावणं जनकात्मजे सहितौ रामसुग्रीवौ उभावा कुरुतां तदा समयं वालिनं हन्तुं तव चान्वेषणं तदा ततस्ताभ्यां कुमाराभ्यां वीराभ्यां स हरीश्वरः किष्किन्धां समुपागम्य वाली युद्धे निपातितः ततो निहत्य तरसा रामो
वालीनमाहवे सर्वरक्ष हरिसङ्गानाम् सुग्रीवमकरोत्पितम् रामः सुग्रीवयोरैक्यम् दैवेव्यम् समजायत हनूमन्तम् च माम् विद्धि तयोर्धूतमिहागतम् स्वराज्यम् प्राप्य सुग्रीवः समानीय हरीश्वरान् त्वदर्थम् प्रेषयामासादिशो दश महाबलान् आदिष्टावानरेन्द्रेण सुग्रीवेण महौजसा द्रिराजप्रतीकाशः सर्वतः प्रस्थितामहिम् ततस्ते मार्गमाणा वै सुग्रीववचनातुराः चरन्ति वसुधाम् कृत्स्नाम् वयमन्ये च वानराः अंगदो नाम लक्ष्मीवान् वालिसूनुर्महाबलः प्रस्थितः कपिशार्दूलो त्रिभागबलसंवृतः तेषां नो प्रविशनस्तानाम् विञ्जे पर्वतसत्तमे भृशं शोकपरीतानाम् अहोरात्रगणगताः ते वयं कार्यनैरास्यात् काल्यस्यातिक्रमेण च भयाच्च कपिराजस्य प्राणां त्यक्तुं व्यवस्थिताः विचित्य वनदुर्गाणि गिरिप्रस्रवाणि च अनासाद्य पदं देव्या प्राणां त्यक्तुं स्वमुद्यता दृष्ट्वा प्रायोपविष्टां च सर्वान् वानरपुङ्गवान् भृशं शोकार्णवे मुग्न पर्यदेवयदङ्गदः तव नाशं च वैदेही वालिनश्च वदं तदा प्रायोपवेशमस्माकं मरणं च जटायुषः तेषां न स्वामि सन्देशात् निराशा न मुमूर्षताम् कार्यहेतोरिवायतस्य कुनिर्वीर्यवान् महान् गृध्रराजस्य सोदरस्य सम्पातिर्नाम गृद्धराट् श्रुत्वा भ्रातुवदं कोपात् इदं वचनमब्रवीत् युवीयान् केन मे भ्राता हतः क्वच निपातितः एतदाख्यातुमिच्छामि भवद्भिर्वानरोत्तमाः अंगदो कथयत्तस्य जनस्थाने महद्वदम् रक्षसा भीमरूपेण त्वामुद्दिश्य यथा ततम् जटायुषो वदं श्रुत्वा दुःखितः सोरुणात्मजः त्वां शशंस वरारोहे वसन्तीं रावणालये तस्य तद्वचनं श्रुत्वा सम्पाते प्रीतिवर्धनम् अंगद प्रमुखास्तूर्णं ततः सम्प्रस्थिता वयम् विद्यादुत्थाय सम्प्राप्ता सागरस्यान्तमुत्तरम् त्वद्दर्शन कृतोत्साहो हृष्टाः सुप्ता प्लवङ्गमः अंगद प्रमुखाः सर्वे वेलोपान्तमुपस्थिताः चिन्तां जग्मुः पुनर्भीताः स्वदर्शन समुत्सकाः तताहं हरिसैन्यस्य सागरं प्रेक्ष्य सीधतः व्यवधूय भयं तीव्रं योजनानां शतं प्लुतः लङ्का चापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणश्च मया दृष्टस्त्वं च शोकपरिप्लुता एतत्ते सर्वमुख्यातं यथा वृत्तमनिन्दिते अभिभाषस्व मां देवी भूतो दासरथेरहम् मां रामकृतोद्योगं त्वन्निमित्तमिहागतं सुग्रीव सचिवं देवी बुध्यस्व पवनात्मजं कुशली तव काकुत्तः सर्वशस्त्रभृतांवरः गुरोराधने युक्तो लक्ष्मणश्च सुलक्षणः तस्य वीर्योवतो देवी भर्तुस्तव हिते रतः अहमेकस्तु सम्प्राप्तः सुग्रीववचनादिह मयेयमसहायेन चरता कामरूपिणा दक्षिणादिगनुक्रान्ता त्वन्मार्गविचयैषिणा
दिष्ट्याहं हरिसैन्यानां त्वन्नाशमनुशोचताम् अपनेष्यामि सन्तापं तवाविगवसंसनात् दिष्ट्या हि मम न व्यक्तं देवी सागरलङ्घनम् शम्यहमिदं दिष्ट्या त्वदर्शनकृतं यशः राघवच्च महावीर्यः क्षिप्रं त्वामिवत्स्यते समित्रबान्धवं हत्वा रावणं राक्षसाधिपम् माल्यवान्नाम वैदेही गिरिणामुत्तमो गिरिः ततो गच्छति गोकर्णं पर्वतं केसरी हरिः स च देवर्षिभिर्दिष्टः पिता मम महाकपिः तीर्थेन दीपतेः पुण्ये सम्भसादनमद्धरत् तस्याहं हरिणः क्षेत्रे जातो वातेन मैथिली हनुमानिति विख्यातस्लोके स्वनैव कर्मणा विश्वासार्थं तु वैदेही भर्तुरुक्ता मया गुणाः अचिराद्राघवो देवी त्वामितो नयिता नगे एवं विश्वासिता सीता हेतुभिः शोककर्षिता उपपन्नैरविज्ञानैर्भूतं तमवगच्छति अतुलं च गता हर्षं प्रहर्षेण च जानकी नेत्राभ्यां वक्रपक्ष्माभ्यां मुमोचानन्दं जलम् चारु तद्वदनं तस्यास्ताम्रशुक्लायते क्षणम् अशोभत विशालाक्षा राहुमुक्त इवोढुराट् हनुमन्तं कपिव्यक्तं मन्यते नान्यतेति सा अतो वाच हनुमास्ताम् उत्तरं प्रियदर्शनाम् एतत्ते सर्वमुख्यातं समास्वसहि मैथिली किं करोमि कथं वा ते रोचते प्रतियाम्यहम् हते सुरे संयति सम्पसादने कपि प्रवीरेण महर्षि चोदनात् ततोऽस्मि वायु प्रभवो हि मैथिली प्रभवातस्तस्प्रतिमच्च वानरः इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 35 सर्गः।